श्री सीताराम कल्याण सर्गः। यस्मिंस्तु दिवसे राजा चक्रे गोदानमुत्तमम्। तस्मिंस्तु दिवसे वीरो युधाजित् समुपेयिवान्। पुत्रः केकयराजस्य साक्षात् भरतमातुलः। दृष्ट्वा पृष्ट्वा च कुशलं राजानमिदमब्रवीत्। केकयाधिपति राजा स्नेहात् कुशलमब्रवीत्। येषां कुशलकामोऽसि तेषां सम्प्रत्यनामयम्। स्वश्रियं मम राजेन्द्र द्रष्टुकामो महीपतिः। तदर्थमुपयातोऽहमयोध्यां रघुनन्दन। श्रुत्वा त्वहमयोध्यायां विवाहार्थं तवात्मजान्। मिथिलामुपयातांस्तु त्वया सह महीपते। त्वरयाभ्युपयातोऽहं द्रष्टुकामः स्वसुहृतम्। अध राजा दशरथः प्रियातिथिमुपस्थितम्। दृष्ट्वा परमसत्कारैः पूजनार्हमपूजयत्। ततस्तामुषितो रात्रिं सह पुत्रैर्महात्मभिः। प्रभाते पुनरुत्थाय कृत्वा कर्माणि कर्मवीत्। ऋषिंस्तदा पुरस्कृत्य यज्ञवाटमुपागमत्। युक्ते मुहूर्ते विजये सर्वाभरणभूषितैः। भ्रातृभिः सहितो रामः कृतकौतुकमङ्गलः। वसिष्ठं पुरतः कृत्वा महर्षीनपरानपि। पितुः समीपमाश्रित्य तस्थौ भ्रातृभिरावृतः। वसिष्ठो भगवानेत्य वैदेहमिदमब्रवीत्। राजा दशरथो राजन् कृतकौतुकमङ्गलैः। पुत्रैर्नरवरश्रेष्ठा दातारमभिकाङ्क्षते। दातृप्रतिगृहीतृभ्यां सर्वार्धाः प्रभवन्ति। स्वधर्मं प्रतिपद्यस्व कृत्वा वैवाह्यमुत्तमम्। इत्युक्तः परमोदारो वसिष्ठेन महात्मना। प्रत्युवाच महातेजा वाक्यं परमधर्मवीत्। कः स्थितः प्रतिहोरो मे कस्याज्ञा सम्प्रतीक्ष्यते। स्वगृहे को विचारोऽस्ति यथा राज्यमिदं तव। कृतकौतुक सर्वस्वा वेदिमूलमुपागताः। मम कन्या मुनिश्रेष्ठा दीप्ता वह्नेरिवार्चिषः। सज्जोऽहं त्वत्प्रतीक्षोऽस्मि वेद्यामस्यां प्रतिष्ठितः। अविघ्नं कुरुतां राजा किमर्थमवलम्बते। तद्वाक्यं जनकेनोक्तं श्रुत्वा दशरथस्तथा। प्रवेशयामास सुतान् सर्वान् ऋषिगणानपि। ततो राजा विदेहानां वसिष्ठमिदमब्रवीत्। कारयस्व ऋषे सर्वान् ऋषिभिः सह धार्मिका। रामस्य लोकरामस्य क्रियां वैवाहिकीं प्रभो। तदेत्युक्त्वा तु जनकं वसिष्ठो भगवान् ऋषिः। विश्वामित्रं पुरस्कृत्य शतानन्दं च धार्मिकम्। प्रपामध्ये तु विधिवद्वेदिं कृत्वा महातपाः। अलञ्चकार तां वेदिं गन्धपुष्पैः समन्ततः। सुवर्णपालिकाभिश्च छिद्रकुम्भैश्च साङ्कुरैः। अङ्कुराढ्यैः सरावैश्च धूपपात्रैः सधूपकैः। शङ्खपात्रैः स्रुवैसृग्भिः पात्रैरक्ष्याभिपूरितैः। लाजपूर्णैश्च पात्रीभिरक्षतैरभिसंस्कृतैः। दर्भैः समैः समास्तीर्य विधिवन्मन्त्रपूर्वकम्। अग्निमाधाय वेद्यां तु विधिमन्त्रपुरस्कृतम्। जुहावाग्नौ महातेजा वसिष्ठो भगवान् ऋषिः।
ततः सीतां समानीय सर्वाभरणभूषितां समक्षमग्ने संस्थाप्य राघवाभिमुखे तदा अब्रवीत् जनको राजा कौसल्यानन्दवर्धनम् इयं सीता मम सुता सह धर्मचरी तव प्रतीच्छ चैनां भद्रं ते पाणिगृह्णीष्व पाणिना पतिव्रता महाभागा छायेवानुगता सदा इत्युक्त्वा प्राक्षिपद्राजा मन्त्रपूतं जलं तदा साधु साध्विति देवानां ऋषीणां वदतां तदा देवदुन्दुभिर्निर्घोषः पुष्पवर्षो महानभूत् एवं दत्त्वा तदा सीता मन्त्रोदकपुरस्कृताम् अब्रवीत् जनको राजा हर्षेणाभिपरिप्लुतः लक्ष्मणा गच्छ भद्रं ते ऊर्मिलामुद्यतां मया प्रतीच्छ पाणिं गृह्णीष्व मा भूत्कालस्य पर्ययः तमेवमुक्त्वा जनको भरतं चाभ्यभाषत गृहाण पाणिं माण्डव्याः पाणिना रघुनन्दना शत्रुघ्नं चापि धर्मात्मा अब्रवीत् जनकेश्वरः श्रुतकीर्त्या महाबाहो पाणिं गृह्णीष्व पाणिना सर्वे भवन्तः सौम्याश्च सर्वे सुचरितव्रताः पत्नीभिः सन्तु काकुत्सा मा भूत्कालस्य पर्ययः जनकस्य वचः श्रुत्वा पाणिन् पाणिभिरस्पृशन् चत्वारस्ते च तच्छ्रुत्वा वसिष्ठस्य मते स्थिताः अग्निं प्रदक्षिणीकृत्य वेदीं राजानमेव च ऋषींश्चैव महात्मानः सभार्या रघुसत्तमाः यथोक्तेन तथा चक्रुर्विवाहं विधिपूर्वकम् काकुत्स्थैश्च गृहीतेषु ललितेषु च पाणिषु पुष्पवृष्टिर्महत्यासीदन्तरिक्षात्सु भास्वरा दिव्यदुन्दुभिर्निर्घोषैर्गीतवादित्रनिस्वनैः ननृतुश्चाप्सरः सङ्घा गन्धर्वाश्च जगुःकलम् विवाहे रघुमुख्यानां तदद्भुतमदृश्यत ईदृशे वर्तमाने तु तुर्योद्गुष्टनिनादिते तिरग्निं ते परिक्रम्य ऊहुर्भार्या महौजसः अथोपकार्यं जग्मुस्ते सभार्या रघुनन्दनाः राजाप्यनुययौ पश्यन् सर्षिसङ्गः सबान्धवः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 370 सर्गः।